नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुञ्जं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरा नमस्करम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पाति गभस्तिभिः येष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदत्कालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः मायेन्द्रं प्रजापानः रूपर्कर्परभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसपतिर्मरीचिमान् तिमिरोन्मथन शम्भुः पश्चमार्पाण्डकोणं मृषुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोरदितेः पुत्रशङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी रज्ञजुक्सामपारगः घनावृष्टिरपां मित्रविन्धवीथी प्लवङ्गमा आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्माण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः नमोग्राय हिमग्नाय शत्रुघ्नायामितात्मने तन्त्रज्ञाय देवाय ज्योतिषां पतये नमः भक्तचामीकराभाय वन्नये विश्वकर्मरे नमस्तमोरुन्दिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सुजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सिद्धेषु जागन्ति भूतेषु कविनिष्कृतवे येष एवाग्निहोत्रं चाकलं त्रिवाग्निहोत्रा मेधस्य कथाश्चैव
शता